श्रीगुरुभ्यो नमः। तपस्संग्रामकवचम् इति श्लोकमारभ्य 28 अष्टविंशतिश्लोकानन्तरं विद्यमानः वचनभागः पठनीयः। मङ्गलश्लोकः। सीता भवः पातु सुमन्त्रतुष्टः सुग्रीवरामः सह लक्ष्मणश्च यो रावणार्यप्रतिमश्च देव्या विभीषणात्मा भरतोऽनुसर्गम्। एकं क्षणं स्क्रीन् शेर् स्वीकरोमि। मया स्क्रीन् शेर् सहैव पाठ्यते किल? ह्यः अपि एवमेव कृतम्। कुत्र डौन्लोड् जातम्? प्रतिमानाटकम्। कुत्र गतम्? इतः अत्र प्रेषितवान् किन्तु अत्र न उपलभ्यते। अत्र लब्धम्, आगतमस्ति। प्रथम अंके गुरुर्मे पादशुश्रूषा अग्रिमश्लोकः अपि समाप्तः। एवं किल? भोः पौराः आर्य अहम् अग्रतो यास्यामि तद्वा अनुगृहीतोऽस्मि इति लक्ष्मणः तद् वल्कलं स्वीकरोति। रामः श्रुतवृत्तान्तैः पौरैः सन्निरुद्धः राजमार्गः। श्रुतं वृत्तान्तं यैः ते पौराः, पौराः नाम पुरवासिनः, नगरवासिनः जनाः, तैः पौरैः सन्निरुद्धः राजमार्गः। राजमार्गम् आच्छाद्य निरोधं कृत्वा ते आगतवन्तः। श्रुतवृत्तान्तैः पौरैः नाम रामः वनवासं गमिष्यति इति वृत्तान्तं ये श्रुतवन्तः तैः पौरैः निरोधः कृतः अस्ति। तैः निरुद्धः राजमार्गः वर्तते। उत्सार्यतां ब्लाक् சன்னிருத்தா ராஜமார்கः அவர்களால் தடுக்கப்பட்டிருக்கு இந்த ராஜமார்க்கம். அதாவது விஷயம் தெரிந்து கொண்ட நகரத்து மக்களால் தடுக்கப்பட்டிருக்கு இந்த ராஜமார்க்கம். ராஜமார்கस्य विशेषः निरुद्धः सम्यक्। उत्सार्यताम् उत्सार्यतां तावत् उत्सार्यतां नाम दूरीक्रियतां किञ्चित् मार्गः क्रियताम् इति रामः वदति। लक्ष्मणः आर्य अहम् अग्रतो यास्यामि उत्सार्यताम् उत्सार्यताम् इति अहम् अग्रतो यास्यामि इति वदन् लक्ष्मणः उत्सारयति, मार्गं करोति। रामः मैथिली अपनीयताम् अवगुण्ठनम्। अवगुण्ठनं नाम इदम् एवम् उपरि धरन्ति किल? मया न ज्ञायते। अस्तु, इदं यत् उपरि टर्बन् सदृशं तत्र किम् आच्छाद्य एतावत् दूरं पर्यन्तम् आगच्छति तद् अवगुण्ठनम् इति उच्यते। अपनीयताम् अवगुण्ठनम् इति सीता यद् आर्यपुत्रः आज्ञापयति, न आर्यपुत्रः यद् आज्ञापयति तथा करोमि इति अपनयति। किं तद् अवगुण्ठनम् एवं स्थापयति, नाम शिरसि अधृत्वा स्कन्धे एव धरति। रामः भो भोः पौराः शृण्वन्तु शृण्वन्तु भवन्तः स्वैरं हि पश्यन्तु कलत्रमेतत् बाष्पाकुलाक्षैर्वदनैर्भवन्तः निर्दोषदृश्या हि भवन्ति नार्यः यज्ञे विवाहे व्यसने वने च। अर्थात राजकुमारी
तत्र नारी इत्युक्तौ किमर्थम् अवगुण्ठनं धरन्ति स्त्रियः इत्युक्तौ अन्ये दोषदृष्ट्या न पश्येयुः इति एतदर्थं खलु नाम सेठ जनाः अत्रापि तत्र इदं तु उत्तरभारतस्य सम्प्रदायः अयं अत्रापि एवं धरन्ति किमर्थम् इत्युक्तौ इदानीं तु मन्दिरे धरन्ति सामान्यतः तैः साम्प्रदायिकैः ध्रियते शिरसि ध्रियते मन्दिरादिषु बहुत्र द्रष्टुं शक्यते तत् इदानीं जनानां दर्शनं भवतु इति एतदर्थं रामः अवगुण्ठनस्य निवारणं करोतु इति देव्याः निकटे वदति तथा उक्त्वा सीता अपि यदा करोति तदानीं रामः वदति स्वैरं हि पश्यन्तु कलत्रम् एतत् पौराः शृण्वन्तु भवन्तः स्वैरं नाम स्वेच्छया भवन्तः पश्यन्तु एतत् कलत्रं नाम पत्नी इत्यर्थः येनां पत्नीं स्वेच्छया पश्यन्तु कीदृशाः भवन्तः बाष्पाकुलाक्षैः वदनैः भवन्तः बाष्पेन आकुलानि अक्षीणि येषां पौराणां ते बाष्पाकुलाक्ष वदनाः बाष्पपर्यकुलाक्षी इति रामायणे अपि बाष्पाम्बु परिपूर्णेन कृष्णवक्राक्षि पक्ष्मणा इति सुन्दरः अस्ति एवं तद्वत् बाष्पाकुलाक्षैः बाष्पेन आकुलानि अक्षीणि येषु वदनेषु तानि वदनानि बाष्पाकुलाक्षवदनानि येषां ते बाष्पाकुलाक्षैर्वदनैः भवन्तः पश्यन्तु स्वैरं पश्यन्तु निर्दोषदृश्या हि भवन्ति नार्यः निर्दोषदृश्याः भवन्ति नाम दोषरहितदर्शनेन द्रष्टुं योग्याः भवन्ति कदा यज्ञे विवाहे व्यसने वने च एतेषु चतुर्षु सन्दर्भेषु अवगुण्ठनं न भवति स्त्रियः एवमेव धरन्ति विवाहोत्तरम् एवं कुर्वन्ति यागसन्दर्भेपि एवम् अवगुण्ठनं विना भवेयुः न ज्ञायते अत्र अस्ति ज्ञायते व्यसने नाम दुःखकाले व्यसनं वने च वनगमनकालेपि अवगुण्ठनं विना स्त्रियः द्रष्टुं शक्यन्ते इति ज्ञायते धर्मशास्त्रस्य विषयः स्यात् निर्दोषदृश्या हि भवन्ति नार्यः यज्ञे विवाहे व्यसने वने च काञ्चिकीयः प्रविश्य कुमार न खलु गन्तव्यम् एष हि महाराजः इदानीं न गन्तव्यम् इति वदति नाम वनगमनार्थं प्रस्थितः रामः किन्तु काञ्चिकीयः मध्ये प्रविश्य कुमार न खलु गन्तव्यम् इति वदति कुतः एष हि महाराजः श्रुत्वा ते वनगमनं वधूसहायं सौभ्रात्र व्यवसित लक्ष्मणानुयात्रम् उत्थाय क्षितितलरेणुरूषिताङ्गः कान्तारद्विरद इवोपयाति जीर्णः इति वदति श्रुत्वा ते वनगमनं श्रुत्वा कीदृशं वनगमनं वधूसहायं वनगमनं भवान् गच्छति इति एकं तदेव दुःखम् इदानीं एवं स्नुषापि गच्छति इति चेत् इतोपि बहु दुःखम् अनुभवति वधूसहायं तव वनगमनं श्रुत्वा इतोपि अधिकम् एकः पुत्रः गच्छति न द्वौ पुत्रौ इदानीं गमिष्यतः सौभ्रात्र व्यवसित लक्ष्मणानुयात्रं वनगमनं श्रुत्वा सौभ्रात्रं नाम भ्रात्रोः मध्ये यः सुभावः सद्भावः तादृश सौभ्रात्र व्यवसित व्यवसायः नाम प्रयत्नः सौभ्रात्रवशात् प्रयत्नपूर्वकं लक्ष्मणः अपि आगच्छति लक्ष्मणः विशेषं वा समस्तपदं समस्तपदमेव सर्वं मिलित्वा एकं पदं सौभ्रात्र व्यवसित लक्ष्मणानुयात्रम् इति एकं पदं तत् कथम् अस्ति पश्यतु ग्रामस्य विशेषः वनगमनस्य विशेषणं कीदृशं वनगमनं सौभ्रात्रेण पश्यतु अहं विग्रहवाक्यं वदामि सौभ्रात्रेण व्यवसितः यः लक्ष्मणः तादृशलक्ष्मणेन अनुयात्रितं यस्य अनुयात्रा यस्य तत् वनगमनं सौभ्रात्र व्यवसित लक्ष्मणानुयात्रम् नाम सौभ्रात्रवशात् भ्रातृस्नेहवशात् व्यवसितः उद्यमशीलः प्रयत्नशीलः यः लक्ष्मणः तादृशलक्ष्मणेन अनुयात्रितं यद् वनगमनं तत् वनगमनं सौभ्रात्र व्यवसित लक्ष्मणानुयात्रं सम्यक् अस्ति किल तादृशं वनगमनं श्रुत्वा तथा च वधूसहायं वनगमनं सौभ्रात्र व्यवसित लक्ष्मणानुयात्रं च
वनगमनं श्रुत्वा उत्थाय क्षितितलरेणुरूषिताङ्गः क्षितितले ये रेणवः सन्ति रेणु नाम पुळिदि डस्ट् रजः क्षितितलरेणुरूषित अङ्गः तद् डस्ट् तस्य अङ्गे रूषितं वर्तते लिप्तं वर्तते तद् पूसपट्ट अदाल् पडियपट्ट रूषित अङ्गः उत्थाय क्षितितलरेणुरूषिताङ्गः दशरथः कान्तारद्विरद इव उपयाति जीर्णः कान्तारद्विरदः इति अस्ति कान्तारद्विरदः नाम कः कान्तारद्विरदोपभया विरदोपभया इति अस्ति कान्तार नाम वनगजः वने गजः नाम अरण्ये वा मन्दिरे वा गजः सर्वदा स्नानादिकं कारयित्वा क्लीन् स्थापयन्ति किन्तु कान्तारद्विरदः रेणुरूषिताङ्गः एव कान्तारद्विरद इव उपयाति जीर्णः उत्थाय उपयाति उत्तिष्ठति झटिति पतति कान्तारद्विरदः यथा भूमौ इतस्ततः लुठनं कृत्वा स्वशरीरं सर्वं रजोमयं सम्पादयति तद्वत् उत्थाय उत्थाय सः क्लेशम् अनुभवति दशरथः जीर्णः नाम बहु श्रान्तः जातः उपयाति जीर्णः जीर्णः द्विरदः इव उपयाति जीर्णः गजः इव जीर्णः नाम मृतः गजः इव इदानीं सः अधः पतति भूमौ पतति इति अर्थः अवगतं वा कान्तारद्विरद इव उपयाति जीर्णः कान्तारद्विरदः जीर्णः इव उपयाति क्षितितलरेणुरूषिताङ्गः उपयाति नाम शरीरे सर्वत्र रजः यथा भवति तथा तादृशीम् अवस्थां जीर्णः कान्तारद्विरद इव उपयाति क्षितितलरेणुरूषिताङ्गः इव उपयाति क्षितितलरेणुरूषिताङ्गः उपयाति इव कान्तार जीर्णः कान्तारद्विरद इव क्षितितलरेणुरूषिताङ्गः उत्थाय उपयाति बहुवारम् उत्तिष्ठति किन्तु रामः पत्न्या सह लक्ष्मणेन च सह वनं गच्छति इति श्रुत्वा इति ज्ञात्वा पुनः पुनः मूर्छां प्राप्नोति इति वदति श्रुत्वा ते ल्यप् ल्यप् उपयाति या प्राप्ति लट् लकार श्रुत्वा ते वनगमनं वधूसहायं सौभ्रात्रव्यवसितलक्ष्मणानुयात्रम् उत्थाय क्षितितलरेणुरूषिताङ्गः कान्तारद्विरद इवोपयाति जीर्णः लक्ष्मणः आर्य इति आह्वयति चीरमात्रोत्तरीयाणां किं दृश्यं वनवासिनां गतेष्वस्मासु राजानः शिरस्थानानि पश्यतु इदानीं लक्ष्मणः पृच्छति आर्य इति किं कर्तव्यं सः काञ्चकीयः आगत्य दशरथः मूर्छां प्राप्नोति इति निवेदयति वयं तु भवान् तु वनगमनं कर्तव्यमिति सत्यप्रतिज्ञां स्वीकृतवान् किं कर्तव्यमिति रीत्या आर्य इति पृच्छति रामः उत्तरं वदति चीरमात्र उत्तरीयाणां चीरं नाम वल्कलं वल्कलमेव उत्तरीयं वर्तते येषां तादृशानाम् अस्माकं किं दृश्यं वनवासिनां दर्शनार्थं किम् अस्ति पीताम्बरादिधारणेन पुत्रं पश्यति चेत् दशरथः सन्तोषं प्राप्नोति वनगमनवेषे अस्मान् सः पश्यति चेत् सम्यक् न भवति अतः अस्माकं दर्शने किमस्ति तथा विशेषः चीरमात्रोत्तरीयाणां किं दृश्यं वनवासिनां इतिवत् गतेषु अस्मासु गतेषु सत्सु सति सप्तमी राजा नः अस्माकं शिरस्थानानि पश्यतु शिरः नाम दूरे गतं चेत् शिरांसि एव त्रयाणां दृश्यते शिरस्थानानि पश्यतु इति निष्क्रान्ताः सर्वे एवं सर्वेपि निष्क्रान्तः इति प्रथमोऽङ्कः द्वितीयोऽङ्कः ततः प्रविशति काञ्चिकीयः प्रविशति भो प्रतिहारव्यापृताः स्वेषु स्वेषु स्थानेषु अप्रमत्ता भवन्तु भवन्तः प्रतिहारव्यापृताः नाम प्रतिहारः नाम राज्ञः दर्शनात् प्राक् एकं सेक्यूरिटी लेवल् वर्तते किल तत्र व्यापृताः ये भटाः तान् उद्दिश्य वदति स्वेषु स्वेषु स्थानेषु अप्रमत्ताः अप्रमत्ताः नाम प्रमादरहिताः प्रमादः नाम अनवधानम् इत्युक्तौ फोकस् विना स्थानमेव प्रमादः इति उच्यते संस्कृते सः दोषः तमिळ् प्रमादः नास्ति
पूर्वमपि मया उक्तमासीत् स्वेषु स्वेषु स्थानेषु अप्रमत्ताः नाम फोकस्ड् भवन्तु भवन्तः इति प्रविश्य प्रतिहारी आर्य किमेतत् इति पृच्छति काञ्चिकीयः एष हि महाराजः सत्यवचनरक्षणपरः दशरथः रामम् अरण्यं स्वेषु स्वेषु स्थानेषु अप्रमत्ताः भवन्तु स्वकीय स्वकीय स्थाने जागरूकतया तिष्ठन्तु प्रमादरहिताः अप्रमत्ताः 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 प्रमादरहिताः भवन्तु इति इत्युक्तौ अवधानम् अनवधानं विना तिष्ठन्तु जागरूकतया तिष्ठन्तु इति आर्य किमेतत् इति प्रतिहारी पृच्छति काञ्चिकीय एष हि महाराजः सत्यवचनरक्षणपरः रामम् अरण्यं गच्छन्तम् उपावर्तयितुम् अशक्तः पुत्रविरह शोकाग्निना दग्धहृदयः उन्मत्त इव बहु प्रलपन् समुद्रगृहके शयानः बहु वदति महाराजः दशरथः रामं सत्यवचनरक्षणपरः दशरथः रामम् अरण्यं गच्छन्तम् उपावर्तयितुं नाम पुनः आगच्छ इति तस्य रिवर्स् कारयितुम् उपावर्तनं नाम மாற்றுதல் உபாவர்த்தயித்தும் மாற்றுவதற்கு அசக்தः ராமனை காட்டுக்கு செல்லக்கூடிய ராமனை மாற்றுவதற்கு முடியாதவனாக சரியா அரண்யம் கச்சந்தம் ராமம் not being able to reverse the Rama who is going unable to dissuade Rama from going to the forest tadeva not being able to deceive Rama who is headed towards father पुत्र विरह शोकाग्निना पुत्र विरहाख्यः यः शोकः तादृश शोक एव अग्निरूपः वर्तते तेन अग्निना दग्ध हृदयः तेन अग्निना हृदयं दग्धम् अस्ति दशरथस्य उन्मत्त इव उन्मत्तः न पैत्यकारனை போல் बहु प्रलपन् बहुवारं प्रलापं कुर्वन् समुद्रगृहके शयानः समुद्रगृहकम् इति रेस्ट् स्वीकरणार्थम् एकं भवनं भवति समुद्रगृहकं रेस्ट् तदेव ओशियन् व्यू स्यात् कदाचित् किन्तु कोसले ओशियन् व्यू भवति वा न भवति अयोध्यायां न भवति समुद्रवत् विशालं भवति तत्र विश्रान्तिं स्वीकरोति राजा तत्र कदाचित् अपेक्षितं चेत् नाटकादिकम् आयोजयति आडिटोरियं वत् बृहत् भवति किन्तु राजा कृते राज्ञः कृते सङ्गीतं वा नाटकं वा किमपि आहत्य एंटरटेन् कुर्वन्ति किन्तु रेस्ट् स्वीकरणार्थम् एकं गृहं भवति तस्य समुद्रगृहकम् इति नाम अवगतं वा समुद्रगृहके शयानः सी हौस् वा सम्मर् हौस् स्यात् नाम बहु वायुः आगच्छति समुद्रवत् इति कृत्वा समुद्रगृहकं तत्रैव विश्रान्तिं स्वीकुर्वन्ति भवेत् न ज्ञायते मेरुश्चलन्निव युगक्षय सन्निकर्षे शोषं व्रजन्निव महोदधिरप्रमेयः सूर्यः पतन्निव च मण्डलमात्र लक्ष्यः शोकाद्भृशं शिथिलदेहमतिर्नरेन्द्रः कीदृशः वर्तते इति वदति मेरुः चलन्निव मेरुः सुदृढः पर्वतः किल सुदृढः पर्वतः चलति चेत् बहु कष्टं भवति किल चलन्निव मेरुः चलन् मेरुः इव वर्तते कदा मेरुः चलति युगक्षय सन्निकर्षे युगक्षयः युगसमाप्तिः भवति चेत् महाप्रलयो भवति तदानीं मेरुपर्वतोऽपि चलति तद्वत् युगक्षय सन्निकर्षण समीपं युगसमाप्तिकालः समीपे आगतः चेत् यथा मेरुः एव चलति तद्वत् नाम दशरथः दृढः तथा पराक्रमशीलः देवासुरयुद्धादिकं करोति तादृशः इदानीं युगक्षय सन्निकर्षे मेरुः एव यथा चलति तद्वत् चलनं प्राप्तवान् अस्ति दशरथः मेरुश्चलन्निव युगक्षय सन्निकर्षे शोषं व्रजन्निव महोदधिरप्रमेयः उदधिः नाम समुद्र महोदधिः नाम महासमुद्रः सः अप्रमेयः महासमुद्रस्य सागरोपमः तस्य उपमानमेव नास्ति अप्रमेयः वर्तते कः भगवतः विशेषणं भवति महोदधेः अपि अप्रमेयः इति विशेषणं सामान्यतः कविभिः उच्यते
नाम समुद्रस्य उपमानं नास्ति, तद्वत् सत्यम् उक्तं किल, तद्वत् अप्रमेयः महोदधिः शोषं व्रजति। शोषं नाम कायिन्द् वरण्डु पोरुतु। महोदधेः वरच्चि नाम शुष्कता भवति वा, किन्तु अत्र दशरथस्य तादृशं जायते। शोषं व्रजन्निव अप्रमेयः महोदधिः शोषं व्रजन्निव। अस्तु, सूर्यः पतन्निव च मण्डलमात्रलक्ष्यः। सूर्यस्य ज्ञानं, सूर्यस्य साक्षात् ज्ञानं क्लिष्टं। साक्षात् सूर्यं न पश्यामः, सूर्यमण्डलं दृष्ट्वा सूर्यः अस्ति इति अवगच्छामः। कुतः? चक्षुषोः क्लेशः भवति। साक्षात् मण्डलमात्रलक्ष्यः भवति सूर्यः। सूर्यः साक्षात् दृष्ट्वा, सूर्यं साक्षात् दृष्ट्वा एव सूर्यः इति लक्षणं न भवति अस्माकं। केवलं मण्डलमात्रलक्ष्यः एव सूर्यः। तादृश प्रभावशाली, तादृशप्रकाशः सूर्यस्य। एतद्वा वयं केवलं वयं सूर्यमण्डलम् एव पश्यामः, तदपि मण्डलमपि पश्य मण्डलस्य दर्शनमपि बहु क्लिष्टमस्ति। किन्तु तस्य कान्त्या तादृशकान्तियुक्तः सूर्यः पतति चेत्, तादृशप्रकाशयुक्तः एव दशरथः आसीत् पूर्वं। महोदधिवत् गाम्भीर्ययुक्तः सूर्य इव प्रकाशयुक्तः। सूर्य इव प्रकाशयुक्तः मेरुपर्वत इव दार्ढ्यं दृढः इति एतादृश प्रभावशाली दशरथः शोकात् भृशं शिथिलदेहमतिः, देहमपि शिथिलं जातं, मतिः अपि शिथिला जाता इति शोकात् भृशं शिथिल। भृशं नाम अत्यन्तं, ரொம்பவே சைथिल्यம் அடைஞ்சிருக்கார். சிதில தேகமதிஹி, தேகத்தாலையும் உடலாலையும் மனதாலையும் சைथिल्यத்தை அடைஞ்சிருக்கார் நரேந்திரஹா. समुद्रगृहके शयानः एवं वर्तते इति दशरथस्य परिस्थितिं काञ्चिकीयः वर्णयति। मेरुः चलन्निव युगक्षय सन्निकर्षे शोषं व्रजन्निव महोदधिरप्रमेयः सूर्यः पतन्निव च मण्डलमात्रलक्ष्यः शोकाद्भृशं शिथिलदेहमतिर्नरेन्द्रः। रामायणं प्रवचने एतत् श्लोकं उपयोक्तुं शक्यते। समीचीनः वर्णनं दशरथस्य परिस्थितिः। प्रतिहारी हा हा एवं गतो महाराजः। प्रतिहारी पृच्छति, एवं वा महाराजः गतः? हा हा काञ्चिकेया भवती गच्छ, भवती इति सा प्रतिहारी इति स्त्रीपात्रम् आरम्भे अपि अस्ति। सामान्यतः प्रतिहारी पुमान् भवति, सेक्यूरिटी, हेड ऑफ सेक्यूरिटी इति उच्यते प्रतिहाररक्षकः। अत्र अस्तु सेक्यूरिटी गार्ड तदर्थमेव प्राकृतभाषायाम् एवमस्ति। भवेत्, कदाचित् स्त्रियः अपि भवितुम् अर्हन्ति इति ज्ञायते। प्राकृत संस्कृत भाषणमपि तेषां दिने अस्ति वा? अस्ति अस्ति। काञ्चिकीयः भवती गच्छ, प्रतिहारी आर्य तथा गच्छ इति वदति, तथा इति निष्क्रान्ता। काञ्चिकीयः सर्वतो विलोक्य सर्वासु दिक्षु पश्यति। अहो न खलु रामनिर्गमन दिनादारभ्य शून्या इव इयम् अयोध्या संलक्ष्यते। कुतः? अत्र व्याख्यानार्थम् अपेक्षा नास्ति। रामनिर्गमन दिनादारभ्य शून्या इव इयम् अयोध्या संलक्ष्यते। कुतः? नागेन्द्राः यवसाभिलाष विमुखाः सास्रेक्षणा वाजिनः ह्रेषा शून्यमुखाः सवृद्ध वनिता बालाश्च पौरा जनाः त्यक्ताहार कथाः सुदीनवदनाः क्रन्दन्त उच्चैर्दिशा रामो याति यया सदार सहजः तामेव पश्यन्त्यमी। यवसाभिलाष विमुखाः इति अस्ति। यवसाभिलाष, यवसा इत्यस्य घासग्रास इति व्याख्याने दृश्यते। अस्तु, नागेन्द्राः नाम उत्तमगजाः। नाग नाम गजः इति एकः गजस्य पर्यायः। नागेन्द्राः नागेन्द्रपालिताय त्यागराजविनुताय इति त्यागराजस्वामिनां प्रथमं कीर्तनस्य मुद्रा अस्ति। तत् कीर्तनं गजेन्द्रस्तुतिवत् तत् स्थाने नागेन्द्र इति गजेन्द्र नागेन्द्रपालिताय इति महान्तः
नागेन्द्राः ते कीदृशाः सन्ति गजाः यवसाभिलाषविमुखाः यवसाभिलाष नाम घासादिकं भक्षयन्ति किल घ्रासः नाम ग्रास एव अभिलाषविमुखाः तत्र अभिलाषविमुखाः नाम तत्र अभिलाषः एव नास्ति घासादिभक्षणे तेषां रुचिर्नास्ति सहस्रेक्षणाः नाम बाष्प अश्रुणा सह ईक्षणाः वाजिनः अश्वाः अपि एवं रोदनं कुर्वन्तः वाजियुक्तैः शनैः इति अयोध्याकाण्डे सुमन्त्रमूर्ति पौरजनाः वाजिनः अश्वः सहस्रेक्षणाः वाजिनः सन्ति वाजिनः तन्न सहस्रेक्षणाः वाजिनः वाजिनः सहस्रेक्षणाः नाम नागेन्द्राः भवन्ति यवसाभिलाषविमुखाः सहस्रेक्षणाः च नागेन्द्राः भवन्ति वाजिनः ह्रेषाशून्यमुखाः ह्रेषाशून्यमुखाः नाम ह्रेषा शब्दं कुर्वन्ति कणैत्तल् इति अश्वस्य शब्दः नेयिङ्ग् NEIGH ह्रेषाशून्यमुखाः वाजिनः सन्ति सवृद्धवनिता बालाश्च पौराजनाः नगरजनाः केवलं नगरजनाः नाम सामान्यजनाः न सवृद्धवनिता बालाश्च नगरवनिताः नगरवृद्धाः नगरबालाः इति सर्वे पौराः जनाः त्यक्त आहारकथाः आहारार्थं किं कर्तव्यम् इति भाषणमपि न कुर्वन्ति कथनं न कुर्वन्ति इत्युक्तौ इदानीं रामलक्ष्मणसीताः त्रयः इति एते वनार्थं गताः इदानीं तत् ज्ञात्वा इदानीं रात्रि सायंकालभोजनार्थं किं कर्तव्यम् इति कथनं कुर्युः किल तद् आहारविषयकथामपि न कुर्वन्ति त्यक्ताहारकथाः दीनवदनाः नाम बहु शोकपूर्णाः परिदापमान मुखम கொண்டவர்கள் சுதீனவதனாः ரொம்ப பரிதாபமான முகம் கொண்டவர்கள் क्रन्दन्तः उच्चैः दिशा क्रन्दन्ति घोषं शब्दं कुर्वन्ति कदरुगिराர்கள் क्रन्दन्तः उच्चैः दिशा नाम दिक् दिशामार्गेण इति अत्र किम् अस्ति क्रन्दन्तः उच्चैः क्रन्दन्तः पश्यन्ति इति अन्वयः दिशा पश्यन्ति नाम दिक् उपयोगेन पश्यन्ति इति अर्थः कथं रामो याति यया दिशा रामः याति दिक् दिशौ दिशः स्त्रीलिङ्गशब्दः किल यया दिशा रामः याति कीदृशः रामः सदारसहजः रामः सदारः पत्नी सहितः सहजः सह जातः सहजः अनुजः लक्ष्मणः सदारसहजः नाम दारैः सहजेन च सहितः रामः यया दिशा याति तां दिशामेव अमी पश्यन्ति अमी जनाः पौराः जनाः पश्यन्ति इति उच्चैः क्रन्दन्तः पश्यन्ति कदरिक्कोण्डु அந்த திசையே பார்க்கிறார்கள் அவகதம் किल नागेन्द्राः यवसाभिलाषविमुखाः साश्रेक्षणा वाजिनः ह्रेषाशून्यमुखाः ह्रे ह्रे इत्येव अस्ति हेषा इत्यपि समीचीनमेव अस्तु सः अपि समीचीनः पाठः द्वयमपि साधुशब्दः कणैत्तल् इत्येव अर्थः ह्रेषाशून्यमुखाः सवृद्धवनिता बालाश्च पौरा जनाः त्यक्ताहारकथाः सुदीनवदनाः क्रन्दन्त उच्चैर्दिशा रामो याति यया सदारसहजस्तामेव पश्यन्त्यमी इति श्लोकः यावदहमपि महाराजस्य समीपवर्ती भविष्यामि काञ्चिकीयः वदति अहं महाराजसमीपे परिक्रम्य अवलोक्य अयं महाराजः महादेव्या सुमित्रया च सुदुस्सहमपि पुत्रविरह समुद्भवं शोकं निगृह्य आत्मानमेव संस्थापयन्तीभ्याम् अन्वास्यमानः तिष्ठति कष्टा खलु अवस्था वर्तते पश्यतु अयं महाराजः कीदृशः वर्तते महादेव्या सुमित्रया च महादेवी कौसल्या ज्येष्ठपत्नी इत्यर्थे महादेवी देवी इत्युक्तौ राजपत्नी इत्यर्थः महादेव्या नाम ज्येष्ठपत्न्या कौसल्यया अथ च सुमित्रया च सह
सुदुस्सहमपि पुत्रविरहं पुत्रविरहः दुस्सहः सुदुस्सहः दुःखेन सोढुं शक्यते दुस्सहः सुदुस्सहमपि नाम सोढुमेव न शक्यते तादृशं दुःखं पुत्रविरहं समुद्भवं शोकं पुत्रविरहेण उत्पन्नं शोकं निगृह्य नाम कंट्रोल कृत्वा तत्र निग्रहणं कृत्वा आत्मानमेव संस्थापयन्तीभ्यां पश्यतु कीदृश्यौ वर्ते सुमित्रा कौसल्या च इति वदति तयोः अपि पुत्रविरह दुःखो भवति किल दुःखं भवति किल सुदुस्सहमपि पुत्रविरहं कंट्रोल कृत्वा द्वाभ्यां क्रियते महाराजसेवा क्रियते अवगतं वा सुदुस्सहमपि पुत्रविरह समुद्भवं शोकं निगृह्य आत्मानमेव संस्थापयन्तीभ्यां इत्युक्तौ टू प्लेस देमसेल्फ इन अ प्लेस ऑफ महाराजा they should be controlling the putra shoka they Sumitra and Kausalya should also be controlling the dukkam of putra shokah evam kila तदेव उच्यते इत्युक्तौ ताभ्यामपि पुत्रशोकस्य नियन्त्रणं कृत्वा दशरथस्य सेवा कर्तव्या महाराजा महादेव्या सुमित्रया च कीदृश्या शोकं निगृह्य आत्मानमेव संस्थापयन्तीभ्याम् आत्मानम् इत्युक्तौ कौसल्या स्वकीयं सुमित्रा च स्वकीयं तत्र संस्थाप्य अन्वास्यमानः तिष्ठति ताभ्याम् अन्वास्यमानः अनुवास्यमानः नाम அவர்களால் அருகில் இருக்கப்படுபவராக தசரதர் இருக்கார் இत्युक्तौ दशरथम् अनुवसतः के कौसल्या सुमित्रा च इति द्वे ताभ्यां दशरथः अन्वास्यमानः तिष्ठति कर्मणि प्रयोगः दशरथम् अनुवसतः ताभ्यां दशरथः अन्वास्यमानः वर्तते इति अवगतं वा कष्टा खलु अवस्था दृश्यते त्रयाणामपि पुत्रशोकः किन्तु इमे द्वे स्वकीय पुत्रशोकं निगृह्य दशरथ समीपे वसतः एवं वसन्त्यौ तस्य न तत्र पुत्रशोक निगृह्य तदर्थं पदं नास्ति एवं तस्य कृते उपचारं कृतः कष्टा खलु अवस्था दृश्यते एष महाराजः पतत्युत्थाय चोत्थाय हा हेत्युच्चैर्लपन् मुहुः दिशं पश्यति तामेव यया यातो रघुद्वहः रघुश्रेष्ठः रामः यया दिशा यातः गतवान् तामेव दिशं पश्यति दिशम् इति अस्ति किल दिशं पश्यति तामेव दिशं पश्यति दिक् दिशौ दिशः स्त्रीलिङ्गशब्दः दिशं दिशौ दिशः शकारान्तः दिशि शब्दः दिशं पश्यति तामेव दिशं पश्यति यया दिशा रामः रघुद्वहः यातः गतवान् तामेव दिशम् उच्चैः हा इति उच्चैः मुहुः लपन् पुनः उच्चैः क्रोशनं कुर्वन् क्रन्दनं कुर्वन् उत्थाय पतति किञ्चित् उत्तिष्ठति हा इति वदन् तां दिशं पश्यन् पुनः पतति इति एवं सः आचरति पतत्युत्थाय चोत्थाय हा हेत्युच्चैर्लपन् मुहुः दिशं पश्यति तामेव यया यातो रघुद्वहः निष्क्रान्तः मिश्रविष्कम्भकः तथा च इदानीं परिस्थितिः कीदृशी वर्तते इति मिश्रविष्कम्भकः काञ्चुकीयः प्रतिहारी इति द्वाभ्यां काञ्चुकीयमुखात् अत्र सीन् दशरथ इदानीं दशरथः कौसल्या सुमित्रा च वर्तन्ते इति कुतः कौसल्यायाः सुमित्रायाश्च दर्शनम् अस्माभिः न कृतं नाटके प्रथमवारं एताभ्याम् इदानीम् आगम्यते इदं सेट्टिङ्ग् रेडि अवगमनं कार्यते तेन किं भवति नूतन महिले द्वे आगते के इमे इति वयं सन्देहं न प्राप्नुमः तर्हि दशरथः सुमित्रा कौसल्या च स्टेज् मध्ये भवन्ति इति वयम् अवगन्तुं शक्नुमः इति मिश्रविष्कम्भकः ततः प्रविशति यथोद्दिष्टः राजा देव्यौ च इदानीं देव्यौ राजा च यथोद्दिष्टं प्रविशतः अत्र स्थापयामः श्वः अनुवर्तामहे पातु सुमन्त्रतुष्टः सुग्रीवरामः सह लक्ष्मणश्च यो रावणार्यप्रतिमश्च देव्या भरतोऽनुसर्गं श्वः पञ्चवादने